श्लोक क्रमांक 20। न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे न जायते म्रियते सिंपल न जायते म्रियते वा कदाचिन नायम भूत्वा भूदीर्घ नायम भूत्वा भूदीर्घ भविता वा न भूयः वापिस भूयः भूदीर्घ भूयः अजो नित्यः शाश्वतोऽयं पुराणो पुराणो अणबाण का ओ की मात्रा न हन्यते हन्य न हन्यते हन्यमाने शरीरे हन्यमाने हन्य तो कैसा बोले हन्य आधा न उसको य हन्य न हन्यते हन्यमाने शरीरे यह त्रिष्टुप छंद है। पूरा श्लोक न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। गीता जी का मूल श्लोक। न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे।